ॐ नमो भगवते वासुदेवाय। नवमस्कन्धः। अथ नवमोऽध्यायः। श्रीशुक उवाच। अंशुमांश्च तपस्तेऽपि गङ्गानयनकाम्यया कालं महान्तं नाशक्नोत् ततः कालेन संस्थितः। दिलीपस्तत्सुतस्तद्वदशक्तः कालमेयिवान् भगीरथस्तस्य पुत्रस्तेऽपेशसु महत्तपः। दर्शयामास तं देवी प्रसन्ना वरदास्मि ते इत्युक्तः स्वमभिप्रायं सशंसावनतो नृपः। कोऽपि धारयिता वेगं पतन्त्या मे महीतले अन्यथा भूतलं भित्त्वा नृपयास्ये रसातलम्। किं चाहं न भुवं यास्ये नरा मय्या मृजन्त्यघं मृजामि तदघं कुत्र राजंस्तत्र विचिन्त्यताम्। भगीरथ उवाच। साधवो न्यासिनः शान्ता ब्रह्मिष्ठा लोकपावनाः हरन्त्यघं तेऽङ्गसङ्गात् ते स्वास्ते ह्यगभिद्धरिः। धारयिष्यति ते वेगं रुद्रस्त्वात्मा शरीरिणां यस्मिन्नोतमिदं प्रोतं विश्वं साटीव तन्तुषु। इत्युक्त्वा स नृपो देवं तपसा तोषयच्छिवं कालेनाल्पीयसा राजंस्तस्येषः समतुष्यत। तथेति राज्ञा विहितं सर्वलोकहितः शिवः दधारावहितो गंगां पादपूतजलां हरेः। भगीरथः स राजर्षिर्निन्ये भुवनपावनीं यत्र स्वपितॄणां देहा भस्मीभूताः श्मशेरते। रथेन वायुवेगेन प्रयान्तमनुधावति देशान् पुनन्ति निर्दग्धा नासिञ्चत् सगरात्मजान्। यज्जलस्पर्शमात्रेण ब्रह्मदण्डहता अपि सगरात्मजा दिवं जग्मुः केवलं देहभस्मभिः। भस्मीभूताङ्गसङ्गेन स्वर्याताः सगरात्मजाः किं पुनः श्रद्धया देवीं ये सेवन्ते धृतव्रताः। न ह्येतत्परमाश्चर्यं स्वरधुन्या यदि होदितम् अनन्तचरणाम्भोज प्रसूताया भवच्छिदः। सन्निवेश्य मनो यस्मिन् श्रद्धया मुनयो मलाः त्रैगुण्यं दुस्त्यजं हित्वा सद्यो यातास्तदात्मताम्। श्रुतो भगीरथाज्ञे तस्य नाभो परोऽभवत् सिन्धुद्वीपस्ततस्तस्मा दयुतायुस्ततोऽभवत्। ऋतुपर्णो नलसखो योऽस्वविद्यामयान्नलात् दत्त्वाक्षहृदयं चास्मै सर्वकामस्तु तत्सुतः। ततः सुदासस्तत्पुत्रो मदयन्तीपतिर्नृप आहुर्मित्रसहं यं वै कल्मषाङ्घ्रिमुत क्वचित् वसिष्ठशापाद्रक्षोऽभूदनपत्यः स्वकर्मणा। राजोवाच। किं निमित्तो गुरोः शापः सौदासस्य महात्मनः एतद्वेदितुमिच्छामः कथ्यतां नरहो यदि। श्रीशुक उवाच। सौदासो मृगयां कञ्चित् चरन् रक्षो जघानः
मुमोच भ्रातरं सोऽथ गतः प्रतिचिकीर्षया। सचिन्तयन्नघं राज्ञः सूदरूपधरो गृहे गुरवे भोक्तुकामाय पक्त्वा निन्ये नरामिषं। परिवेक्ष्यमाणं भगवान् विलोक्या भक्ष्यमञ्जसा राजानमसपत्क्रुद्धो रक्षो ह्येवं भविष्यसि। रक्षः कृतं तद्विदित्वा चक्रे द्वादशवार्षिकं सोऽप्यपौञ्जलिनादाय गुरुं सप्तुं समुद्यतः। वारितो मदयन्त्यापो रुशतीः पादयोर्जहौ दिशः खमवनीं सर्वं पश्यन् जीवमयं नृपः। राक्षसं भावमापन्नः पादे कल्मासतां गतः व्यवाय काले ददृशे वनौको दम्पती द्विजौ क्षुधार्तो जगृहे विप्रं तत्पत्न्याः कृतार्थवत् न भवान् राक्षसः साक्षादिक्ष्वाकूणां महारथः। मदयन्त्याः पतिर्वीर नाधर्मं कर्तुमर्हसि देहि मे पत्यकामाया अकृतार्थं पतिं द्विजं। देहोऽयं मानुषो राजन् पुरुषस्याखिलार्थदः तस्मादस्य वधो वीर सर्वार्थवध उच्यते। एष हि ब्राह्मणो विद्वांस् तपःशीलगुणान्वितः आरिराधयसुर्ब्रह्म महापुरुषसंज्ञितं सर्वभूतात्मभावेन भूतेष्वन्तर्हितं गुणैः। सोऽयं ब्रह्मर्षिवर्यस्ते राजर्षिप्रवराद्विभो कथमर्हति धर्मज्ञ वधं पितुरिवात्मजः। तस्य साधोरपापस्य भ्रूणस्य ब्रह्मवादिनः कथं वधं यथा बभ्रोर्मन्यते सन्मतो भवान्। यद्ययं क्रियते भक्षस्तर्हि मां खादपूर्वतः न जीविष्ये विना येन क्षणं च मृतकं यथा। एवं करुणभाषिण्या विलपन्त्या अनाथवत् व्याघ्रः पशुमिवाखादत् सौदासः शापमोहितः। ब्राह्मणी वीक्ष्य दिधिसुं पुरुषादेन भक्षितं शोचन्त्यात्मानमुर्वीशमसपत्कुपिता सती। यस्मान्मे भक्षितः पाप कामार्तायाः पतिस्त्वया तवापि मृत्युराधानादकृतप्रज्ञदर्शितः। एवं मित्रसहं सप्त्वा पतिलोकपरायणा तदस्थीनिशमिद्धेऽग्नौ प्रास्य भर्तुर्गतिं गता। विशापो द्वादशाब्दान्ते मैथुनाय समुद्यतः विज्ञाय ब्राह्मणी शापं महिष्या स निवारितः। तत ऊर्ध्वं स तत्याज स्त्रीसुखं कर्मणा प्रजाः वसिष्ठस्तदनुज्ञातो मदयन्त्यां प्रजामधात्। सा वै सप्तसमा गर्भमबिभरन्नभ्यजायत जघनेश्मनोदरं तस्याः सोऽस्मकस्तेन कथ्यते। अस्मकान्मूलको जज्ञे यः स्त्रीभिः परिरक्षितः नारीकवच इत्युक्तो निःक्षत्रे मूलकोऽभवत्। ततो दशरथस्तस्मात् पुत्र ऐडविडस्ततः राजा विश्वसहो यस्य खट्वाङ्गश्चक्रवर्त्यभूत्। यो देवैरर्थितो दैत्या
नवधेत् युधि दुर्जयः मुहूर्तमायुर्ज्ञात्वैत्य स्वपुरं सन्दधे मनः। न मे ब्रह्मकुलात् प्राणाः कुलदैवान्न चात्मजाः न श्रियो न महीराज्यं न दाराश्चातिवल्लभाः न बाल्येऽपि मतिर्मह्यमधर्मे रमते क्वचित् न पश्यमुत्तमश्लोका दन्यत् किञ्चन वस्त्वहम्। देवैः कामवरो दत्तो मह्यं त्रिभुवनेश्वरैः न वृणेतमहं कामं भूतभावनभावनः। ये विक्षिप्तेन्द्रियधियो देवास्ते स्वहृदि स्थितं न विन्दन्ति प्रियं शश्वदात्मानं किमुतापरे। अथेशमाया रचितेषु सङ्गं गुणेषु गन्धर्वपुरोपमेषु रूढं प्रकृत्यात्मनिवेश्वकर्तुर्भावेन हित्वा तमहं प्रपद्ये। इति व्यवसितो बुद्ध्या नारायणगृहीतया हित्वान्यभावमज्ञानं ततः स्वं भावमाश्रितः। यत्तद्ब्रह्मपरं सूक्ष्ममशून्यं शून्यकल्पितं भगवान् वासुदेवेति यं गृह्णन्ति हि सात्वताः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सूर्यवंशानुवर्णने नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु।